हरिः ॐ विशरोरराटामासि पिशरोः श्रप्त्रेस्थो पिशरोः स्योरासि पिशरोरध्रुवोऽसि वैष्णवासि पिशरवेतवा महायोगपीठे तटे भीमरथ्यां वरं पुण्डरीकाय धातुं मुनीन्द्रैः समागत्य तिष्ठं तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं वसुदेवसुतं देवं कंसचाणूरमर्दनम् देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। प्रातः पूजनार्थे गन्धाक्षुतपुष्पैः सम्पूज्य अथ धूपः वनस्पतिरसोद्भूतो गन्धाढ्यो गन्ध उत्तमः आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपम् आघ्रापयामि साज्जञ्जवरदसंयुक्तं वह्निरां योजितं मया दीपं गृहाण देवेश त्रैलोक्यतिमिरापः। दीपं दर्शयामि धूपदीपान्ते उपहारनैवेद्यं निवेदयामि। चतुष्कोणमण्डलं कृत्वा तदुपरि नैवेद्यपात्रं निधाय गायत्रीमन्त्रेण पात्रान् सम्प्रोक्ष धेरवाः अमृते कृत्या सत्यन्त्वरतेन परिषिञ्चामि। ॐ प्राणायो स्वाहा। ॐ अपानायो स्वाहा। ॐ व्यानायो स्वाहा। ॐ उदानायो स्वाहा। ॐ समानायो स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणायो स्वाहा। ॐ अपानायो स्वाहा। ॐ व्यानायो स्वाहा। ॐ उदानायो स्वाहा। ॐ समानायो स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। करोत्वरतरार्थे चन्दनं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। अथ मङ्गलारार्तिक्यदीपं दर्शयामि। शिरडीमासे पंढरपूर साई बाबार मावर बाबार मावर साई बाबार मावर शुद्ध भक्ती चंद्र बागा भाव पुंडलिक जागा पुंडलिक जागा भाव पुंडलिक जागा याहो याहो अवघे जन करू बाबांचे वंदन साईंचे वंदन करू बाबांचे वंदन गणू म्हणे बाबा साई नाव भाव माझे आई भाव माझे आई नाव भाव माझे आई। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। श्री गणेशाय नमः। श्रीमात्रे नमः। देवाय नमः। लक्ष्मीदेवी नमः। श्री महाविष्णुवे नमः। ब्रह्म विष्णु महेश्वर स्वरूप श्री दत्तात्रेय नमः। श्री दत्ता शरणं मम। श्री पाण्डुरङ्गाय नमः। श्री पाण्डुरङ्गा शरणं मम। ओम नमो नारायणाय नमो भगवते वासुदेवाय नमः। गोविन्दाय नमः। अनन्तपद्मनाभेश्वराय नमः। अच्युताय नमः। पद्मनाभ दामोदराय नमः। अक्षधनुस्वरूपः श्री विश्वावसनाम संवत्सरे श्री विश्वावसनाम संवत्सरे दक्षिणायने हिमवन्त ऋतौ पुष्यमासे बहुलपक्षे शुभवासर्याय नमः। सौम्यवासरे बुधवार गणपतिवार शुभवार शुभ नक्षत्र शुभतिथौ प्रातःकालः समर्थ सद्गुरु शिरडी साईनाथ महाराज की जय। ओम श्री गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर् साक्षात् परं ब्रह्म तस्मै श्री साईनाथ गुरवे गुरुवे सर्वलोकानां भिषजे भवरोगिणां निधे सर्वविद्यानां श्रीमेध दक्षिणामूर्तये श्रीकृष्ण परमात्मने नमः। श्री तुलसीदलमालस्वर एकादश पर्वदिने नमः। ओम पुष्यमासेन बहुपुष्य बहुलपक्षे एकादश पर्वदिने नमः। तुलसीदलमालं समर्पयामि। ओम श्रीकृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम पाण्डुरङ्गाय नमः। ओम नमो नमो नारायणाय नमो भगवते वासुदेवाय नमः। शिरडी साईनाथ महाराज की जय। ओम श्री गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर् साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम श्री गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर् साक्षात् परं ब्रह्म तस्मै श्री साईनाथ गुरुवे गुरुवे सर्वलोकानां भिषजे भवरोगिणां निधे सर्वविद्यानां श्री मेधा दक्षिणामूर्ति साई बाबा की जय। शिरडी वाले महाराज की जय।